हेरम्बासुरपूजितो गुणमयो लम्बोदराश्रीयुतो श्रीशुण्डो गजकर्णको गजमुखो गम्भीरविद्यो गुणी गौर्यापुत्र गणेश्वरो हरसुतो गोविन्दपूजाकृतो यात्रा जन्म विवाह यज्ञसमये ऊर्जात् सदा मङ्गलम्। ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। श्रीनवग्रहस्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। दधिशङ्कतुषाराभं क्षीरोद्धार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिका श्यामं रूपेणा प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुकाञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा दिवारात्रो विघ्नशान्तिर्भविष्यति। नर नारी नृपाणां च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। सूर्यमथेन्दुरोच्चपदवीं शनमङ्गलां मङ्गलां सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रां सुखां शंसनि राहोर्बाहुबलं करोतु सततं केतुः कुलस्योन्नतिं नित्यां प्रीतिकरा भवन्तु मम ते सर्वेऽनुकूलाग्रहा सर्वे प्रसन्नाग्रहा। महर्षि व्यास विरचितं नवग्रह स्तोत्रं नवग्रह देवता अर्पणमस्तु। मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलायस्तनो हरिः। खर्वं स्थूलतरं गजेन्द्रवदनं लम्बोदरं सुन्दरं विघ्नेशं मधुगन्धलब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारिताहितजनं सिन्दूरशोभाकरां वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदां कामदाम्। माटी मिथिला के YouTube channel पर आप सभी का स्वागत है। इस पेज को लाइक, सब्सक्राइब और कमेंट ज़रूर करें। धन्यवाद।